कल्याण विश्वद कल्याण वेंकटेश कल्याण विश्वद कल्याण
कांताय कल्याण निधये निधयेर्धिनां श्रीवेंकट निवासाय श्रीनिवासाय ते नमः। श्रौत स्मार्त आदिकं कर्म निखिलं येन सूत्रितं तस्मै समस्त वेदार्थ विधे विकनसे नमः। श्री गोविंद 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 श्री महाविष्णोः आज्ञेय प्रवर्तमानस्य अद्य ब्रह्मणः द्वितीय परार्थे श्री श्वेतवराह कल्पे वैवस्वतमन्वन्तरे कलियुगे प्रथम पादे जम्बूद्वीपे भारतवर्षे शकाब्दे मेरोः दक्षिणे पार्श्वे श्री आदिवराह क्षेत्रे वेंकटाचले श्री श्रीनिवासस्वामिनः सन्निधौ अस्मिन् वर्तमानेन व्यावहारिक चांद्रमानेन प्रभवादि षष्ठी संवत्सराणां मध्ये शुभयोग शुभकरण एवं गुण विशेषण विशिष्टायाम् अस्यां शुभतिथौ श्री श्रीनिवासस्वामिनः प्रीत्यर्थं मम गोत्रोद्भवस्य మీ గోత్రనామాలు స్మరించుకోండి. మమ నామధేయస్య మీ పేర్లు స్మరించుకోండి. ధర్మపత్ని సమేతస్య మీ భార్య పేరు స్మరించుకోండి. సహకుటుంబస్య మీ పిల్లల పేర్లు మీ కుటుంబ సభ్యుల పేర్లు స్మరించుకోండి. क्षेम स्थैर्य धैर्य वीर्य विजय अभय आयु आरोग्य ऐश्वर्याणाम् अभिवृद्ध्यर्थं धर्मार्थ काम्यमोक्ष चतुर्विध पुरुषार्थ सिद्ध्यर्थं राजद्वारे राजमुखे सर्वकार्य आनुकूल्यत सिद्ध्यर्थं लोकक्षेमार्थं श्री श्रीनिवासस्वामिनः कल्याणोत्सवं आचार्यमुखेन वैखानस भगवत शास्त्रोक्तमार्गेण अहं कारयिष्ये। सर्वं श्री श्रीनिवासार्पणमस्तु। तानिन्द्रियावतः करो सर्वमायुरपाशदां सर्वेभ्यो श्री वैष्णवेभ्यो नमः। श्रीमते विघ्नसे नमः। भृगुमरीचत्रिकश्यपेभ्यो नमः। इदं ब्रह्म पुणीमहे ब्रह्मा पुनातो। ओम निरुपमगुणसिन्धुर्नित्यलक्ष्मी समेतो निखिल निगमवेद्यो निस्तुलो वेङ्कटेशः निचरण समर्चा शक्त भक्तो गरक्षी निवसतो हृदये मे स्वांग्रि भक्तिं विदन्वन् शुक्लां वरदरं विष्णुं शशिवर्णं चतुर्भुजं प्रसन्नवदनं ध्यायेत् सर्वविघ्नोपशान्तये। तदेव लग्नं सुदिनं तदेव ताराबलं चन्द्रबलं तदेव विद्याबलं देवबलं तदेव लक्ष्मीपते युगं स्मरामि। स्रोतस्मार्तार्थिकं कर्म निखिलं येन सूत्रदं तस्मै समस्त वेदार्थविदे विकनसे नमः। श्रीलक्ष्मीवल्लभारम्भां विकणो मणिमध्यमाम् अस्मदाचार्यपर्यन्तां वन्दे गुरुपरम्पराम्। भगवतो फलेन भगवतो वीर्येण भगवतस्तेजसा भगवतः कर्मणा भगवतानुगृहीतो
भगवतानुध्यातो भगवन्ध्यात्वा भगवत्कर्म करिष्यामि तत् भगवाननुमन्यताम् प्राणानायम्याम् ओम भूः अस्य देवदेवस्य भगवतो नारायणस्य श्रीपतेः पुरुषोत्तमस्य श्रीमदखिलाण्डकोटिब्रह्माण्डनायकस्य श्रीभूसमेत श्री श्रीनिवासस्वामिनः वैवाहिकमहोत्सवकर्मणि सर्वोपकरणशुद्ध्यर्थं वृद्ध्यर्थं शान्त्यर्थम् अभ्युदयार्थं च शुद्धिपुण्याहवाचनं करिष्ये आदौ निर्विघ्नेन परिसमाप्त्यर्थं विश्वक्सेनाराधनं करिष्ये तदङ्गत्वेन करकाराधनं करिष्ये ओम धारासु सप्तशतमानशेषु सरस्सरित्सु परिपूरितेषु अपोऽपि गृह्णन् प्रतिपादयिष्ये कृणोमि धत्तागुं सुचिरगुं सुशर्मा इदमापश्यवा शिवतमा शान्ता शान्ततमा शुभा शुभतमा पोता पोततमा पुण्या पुण्यतमा मेध्या मेध्यतमा अमृत अमृतरसाः पूता ब्रह्म पवित्रेण पोता सूर्यस्य रश्मिभिः एते शतं वर्णे सहस्रं यज्ञयाः पाशाविततात् पुरत्रा तेभ्यो न इन्द्रस्य वितोत विष्णुर्विश्वे देवा मुञ्जतमर्तस्वस्य ओम ओम भोः वर्णमावाहयामि प्रदेशमावाहयामि रक्ताम्बरधरमावाहयामि यादस्पतिमावाहयामि वर्णाय नमः इदमासनं वर्णाय नमः पाद्यं समर्पयामि अर्घ्यं समर्पयामि आचमनीयं समर्पयामि पुण्यपुष्पैः पूजयामि वर्णाय नमः गुडोपहारं निवेदयामि ताम्बूलं समर्पयामि वर्णाय नमः सर्वोपचारार्थम् अक्षतान् समर्पयामि सुप्रीतः सुप्रसन्नो वरदो भवतु ओम आग्नेयो यस्माद्यजामहे त्वा विश्वेशधात्वं महितो निशम्भो ओम वैराजन्ते सुहतन्निदत्तां प्रैषामि दिशो विपदानामनाभिर्यामे सस्तां दनितां ददातु पद्माकारमण्डले विश्वक्सेनमावाहयामि शान्तमावाहयामि हरमावाहयामि अमितमावाहयामि नित्यानपायनमावाहयामि तद्दक्षिणे सूत्रवतीमावाहयामि वामे जयामावाहयामि सूत्रवती जय सहित श्री विश्वक्सेनाय नमः आसनं परिकल्पयामि पाद्यं समर्पयामि अर्घ्यं समर्पयामि आचमनीयं समर्पयामि पुण्यपुष्पैः पूजयामि गुडोपहारं निवेदयामि ताम्बूलं समर्पयामि सर्वोपचारान् समर्पयामि भविद्भिरनिज्ञाता सुपुण्यं पुण्याहं वाचयिष्ये वाच्यतां सुपुण्याहं करोमि कुरुष्व स्वस्ति सुप्रोक्षितमस्तु अस्तु प्रजापतिः प्रीयतां प्रीतां प्रजापतिः शाम्यन्तु घोराणि शाम्यन्तु पापानि शाम्यन्तु एतयः शुभानि वर्धन्तां वर्धतां शुभानि शाम्यन्तु घोराणि शाम्यन्तु पापानि शाम्यन्तु एतयः शुभानि वर्धन्तां वर्धन्तां शुभानि शाम्यन्तु घोराणि शाम्यन्तु पापानि शाम्यन्तु एतयः शुभानि वर्धन्तां वर्धन्तां शुभानि ओम अतो देवा अवन्तनो यतो विष्णुर्विचक्रमे पृथिव्या सप्तधामभिः इदं विष्णुर्विचक्रमे त्रेधानदे पदं समूढमस्य पागुंसरे त्रीणि पदा विचक्रमे विष्णुर्गोपाधा आभ्यः ततो धर्माणि धारयन् पश्यतयतो व्रतानि पश्पशे इन्द्रस्य युज्यशका तद्विष्णोः परमं पदगुं सदा पश्यन्ति सूरयः दिवि वचक्षुरादधं तद्विप्रासो विपन्यवो जाग्रवागुं सस्यमिन्दते विष्णोर्यत् परमं पदं द्रविणोधात् द्रविणसस्रस्य त्रिविणोधा सनरस्य प्रियं सद द्रविणोधा वीरवते मिषन्नो द्रविणोधारा आसते दीर्घमायुः शतञ्जी इव शरदो वर्धमानः शतं हे एमन्तां शतमवसन्तां शतमिन्द्राग्ने सविता बृहस्पतिश्शतायुषा हविषेमं पुनर्दुः भद्रं कर्णेभिः शृणुयाम देवा भद्रं पश्ये माक्षभिर्यजत्राः स्थिररङ्गे ईस्तुष्टवागुंसस्तनोभिर्यशेम देवहितं यदायुः शतमिन्न शरदो अन्तिदेवा यत्राणश्चक्राजरसं तनूनां पुत्रासो यत्र पितरो भवन्ति मानो मध्यारे जुषता युद्गन्तो ओह अदितिज्योरदितिरन्तरिक्षमदितिर्माता स पिता स पुत्रः विश्वे देव अदितिः पञ्चजना अदितिर्जातमदितिर्जनित्वं यत्पुण्यं नक्षत्रं तद्भट्कुर्वेदोपव्युषं यदा वै सूर्य उदेति अथ नक्षत्रं नयति यावत् तत्र सूर्यो गच्छेत् यत्र जगन्यं पश्येत् तावत् गुद्वेतैत्कारिष्यात् पुण्याः एव कुरुते ओम भो श्री श्रीनिवासस्वामिनः वैवाहिकमहोत्सवकर्मणि पुण्याहं भवन्तो भ्रवन्तो पुण्याहं कर्मणोऽस्तु पुण्याहं भवन्तो भ्रवन्तो पुण्याहं कर्मणोऽस्तु पुण्याहं भवन्तो भ्रवन्तो पुण्याहं कर्मणोऽस्तु स्वस्ति न इन्द्रो वृद्धश्रवा स्वस्ति नः पूषा विश्ववेदाः स्वस्ति नस्तार्क्ष्योरिष्टनेमि स्वस्ति नो बृहस्पतिर्ददातु श्री श्रीनिवासस्वामिनः वैवाहिकमहोत्सवकर्मणि पुण्याहं स्वस्तिं भवन्तो भ्रवन्तो कर्मणे स्वस्ति पुण्याहं स्वस्तिं भवन्तो भ्रवन्तो कर्मणे स्वस्ति पुण्याहं स्वस्तिं भवन्तो भ्रवन्तो कर्मणे स्वस्ति ऋग्यास्म हव्यै नम सोम सत्य मित्रं देवं मित्रधेयन्नोऽस्तु अनुराधान् हविषा वर्धयन्तः शतञ्जीवेम शरदस्सवीराः श्री श्रीनिवासस्वामिनः वैवाहिकमहोत्सवकर्मणि पुण्याहं वृद्धिं भवन्तो भ्रवन्तो कर्मरुज्यतां पुण्याहं वृद्धिं भवन्तो भ्रवन्तो कर्मरुज्यतां पुण्याहं वृद्धिं भवन्तो भ्रवन्तो कर्मरुज्यतां
वृद्धिः समृद्धिः पुण्याहं समृद्धिः आपो हिष्टामयो भवस्तान ऊर्जेत धादन महेरण यचक्षसे यो वश्यवतमोरसस्तस्य भाजयते हनः उषतीरेव मातरः तस्मा अरङ्गमाम वो यस्य क्षया यजन्वधाम् आपो जनेता जनः श्री श्री पवमानस्वर्जनः पवित्रेण विचर्षणिः यः पोता स पुनातुमा पुनन्तु मादेव जनाः पुनन्तु मनवो धिया पुनन्तु विश्व आयवः जातवेदः पवित्रवद पवित्रेण पुनाहिमा शुक्रेण देवदीज्यद अग्ने कृत्वा कृतो गुम्रणु यत्ते पवित्रमर्चिषि अग्ने विरदमन्तरा ब्रह्मतेन पुनीमहे उभाभ्यां देवसवितः पवित्रेण सवेन च इदं ब्रह्म पुनीमहे वैश्वदेवी पुनति देव्यागात् यस्यै बह्वीस्तन्वो वेदपृष्ठाः तया मतन्तः सदमाज्येषु वयगुस्यामपतयोरहीनां वैश्वानरो रश्मिभिर्मापणातो वातः प्राणेने शिरोमयो भोः द्यावा पृथिवी पयसापयोभिः हृतावरी यज्ञिये मापुनीतां बृहद्भिः सवितस्त्रुभिः वरशिष्टैर्देवमन्मभिः अग्ने दक्षैः पुनाहिमा येन देवा अपुनतां येनापो दिव्यङ्कषः तेन दिव्येन ब्रह्मणा इदं ब्रह्म पुनीमहे यः पावमानीरध्येति ऋषिभिः संवृतगुं रसं सर्वगुं सपूतमश्नाति स्वरितं मातरिश्वना पावमानीर्यो अध्येति ऋषिभिः संवृतगुं रसं तस्मै सरस्वती दुहे क्षीरगुं सर्पिर्मधूदकं पावमानीर्स्वस्तयनीः सुदुर्गाहि प्रयस्वतीः ऋषिभिः संवृतो रसः ब्राह्मणेष्वमृतगुं हितं दिशन्तनः इमं लोकमदं मदो अमं कामान् समर्दयन्तनः देवैः देवैः समावृताः पावमानीः स्वस्तयनीः सुदुगाहि कृतश्रुतः ऋषिभिः संवृतो रसः ब्राह्मणेष्वमृतगुं हितं येन देवाः पवित्रेण आत्मानं पुनते सदा तेन सहस्रधारेण पावमान्यः पुनन्तु मां प्राजापत्यं पवित्रं शतोद्यामकं हिरण्मयं तेन ब्रह्मविदो वयं पूतं ब्रह्म पुनीमहे इंद्रस्सु नीति सहमापुनातो सोमस्वस्यावरणः समीच्या यमो राजा प्रमृणाभिः पुनातु मां जातवेदा मोर्जयन्त्यापुनातो तच्चंयोरावृणीमहे गातुं यज्ञाय गातुं यज्ञपतये दैवी स्वस्तिरस्तु नः स्वस्तिर्मानुषेभ्यः ओर्ध्वञ्चि गातुभेषजं शन्न अस्तुद्युपदे शञ्चतुष्पदे ॐ शान्तिः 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 प्राच्यां दिशि देवा ऋत्वजो मार्जयन्तां दक्षिणायां दिशिमासा पितरो मार्जयन्तां प्रतीच्यां दिशि गृहाः पशवो मार्जयन्ताम् उदीच्यां दिश्यापवोषधयो वनस्पतयो मार्जयन्ताम् ऊर्ध्वायां दिशि यज्ञः संवत्सरो यज्ञपतिर्मार्जयन्ताम् अधोधराधरैर्नागेभ्यो मार्जयन्ताम् अनोरणीयान् महतो महीयान् आत्मा गुहायां निहितोऽस्य जन्तोः तमक्रतुं पश्यति वीतशोको धातुः प्रसादान् महिमानमीशम् सप्त प्राणाः प्रभवन्ति तस्मात् सप्तार्चिषः समितः सप्त जिह्वाः सप्त इमे लोका येषु चरन्ति प्राणा गुहाशयां निहिताः सप्त सप्ताम् अतः समुद्रा गिर्यश्च सर्वेऽस्मात् स्यन्दन्ते सिन्धवः सर्वरूपाः अतश्च विश्वावोषधयो रसाः स एनैष भूतस्तिष्ठत्यन्तरात्मा ब्रह्मा देवानां पदवीः कवीनां ऋषिर्विप्राणां महिषो मृगाणां श्येनो गृद्रा नागस्वरतिर्वरा नागुं सोमः पवित्रमत्येतिरेवन् वरुणाय नमः विश्वक्सेनाय नमः पुनः पाद्यार्घ्याचमनीयं समर्पयामि वरुणाय नमः विश्वक्सेनाय नमः सर्वोपचारान् समर्पयामि वरुणाय नमः विश्वक्सेनाय नमः क्षेमार्थं पुनरागमनाय च
श्रीनिवासस्वामिनः वैवाहिकमहोत्सवकर्मणि रक्षाबन्धनाराधनं करिष्ये। ओं यमर्पयन्ति मुनयो हविर्योजो हिजानिर्विपदा विराजन् तम्मयि दोषाय यस्याननाग्नो विपिनानि पतन्तु। ओं शेषमावाहयामि सहस्रशीर्षमावाहयामि अनन्तमावाहयामि नागराजमावाहयामि। शेषाय नमः इदमासनं शेषाय नमः पाद्यं समर्पयामि अर्घ्यं समर्पयामि आचमनीयं समर्पयामि पुण्यपुष्पैः पूजयामि गुडोपहारं निवेदयामि ताम्बूलं समर्पयामि। शेषाय नमः सर्वोपचारान् समर्पयामि। ओं स्वस्ति नो मिमीतामश्विना भग स्वस्ति देव्यतिर्नर्वणः स्वस्ति पूषा असुरो ददातन स्वस्ति द्यावा पृथिवी सुचेतना स्वस्तये वायुमुपप्रवामहे सोमं स्वस्ति भवानस्येस्पतिः बृहस्पतिं सर्वगणं स्वस्तये स्वस्तय आदित्याशो भवन्तनः विश्वे देवानो अद्या स्वस्तये वैश्वानरो वसुरग्निस्वस्तये देवा अवन्त्रुभव स्वस्तये स्वस्तिनो रुद्रः पातुं हासः स्वस्तिमित्रावृणा स्वस्तिपद्ये रेवतीं स्वस्ति न इन्द्रश्चाग्निश्च स्वस्तिनो अर्धे कृतिं स्वस्ति पन्थामनुचरेम सूर्या चन्द्रमसा आविमां पुनर्दर्दाग्नता जानता सङ्गमेमहि स्वस्तिनन्तार्क्षमरिष्टनेमिन् महद्भो ओतं वायसं देवतानाम् असुरग्नमिन्द्रसकं समुच्चु बृहज्जु सोनारु विवारुहेम अम्होम च माङ्गिरसङ्गयं च स्वस्त्यात्रयं मनसा सुतार्क्ष्यं प्रियतपाणिशरणं प्रपद्ये स्वस्ति सम्भाजे शोभयन्नो अस्तु शुभागुं शुभम्।
श्री श्रीनिवासस्वामिनः वैवाहिकमहोत्सवकर्मणि आघारकर्म करिष्ये। ओम ये तोन्विन्द्रं स्थवाम शुद्धं शुद्धेन शाम्ना शुद्धैरुक्तैर्वा वृद्धांशं शुद्ध आशीर्वान् ममत्वम् इंद्रशुद्धो न आगहे शुद्ध शुद्धाभिरोतिभिः शुद्धो रयिन्निधा आरया शुद्धो मम सौम्यः इंद्रशुद्धो हिनो ओरयिं शुद्धो रत्नान् दाशसे शुद्धो वृत्राणि दिग्दशे शुद्धो वाजं शाशसि मयि देवाद्रवणमायि जनता मय्यासीरस्तु मयि देवहूतिः दैव्या होता रावणशन्त पूर्वेरिष्टास्याम तन्वा सुवीराः मक्षं यजन्त मम यानि हव्याकूतिः सत्यामनसो मे अस्तु ये नो मानिकां कथमर्चनाहं विश्वे देवासो अधिवोचतामे दैवी षडर्वीर्णः कृणोत विश्वे देवास इहवीरयद्धं माह अस्महि प्रजया मातनोभिर्मारदामद्विषदे सोमराजन् जातवेदो उद्दन्यमानमस्य अमेद्यमपपाप्मानं यजमानस्य हन्तु शिवानस्सन्तु प्रतिसश्चनो माता पृथिवीतोकशातां जातवेदो भुवनस्य रेत ईसञ्च तपसो यज्ञ निश्यते अग्निमश्वत्थादरे अव्यवाहकं शमी गर्भाज्जनयन् व्योमयो भूः घृतप्रतीको घृत्यो निरग्निर्घृतैः समिद्धो घृतमस्यान्नं घृतप्रशस्वा सरितो वहन्ति घृतं पिबन् श्रीजा यक्षदेवान् आयुर्दा अग्ने हविषो शशानो घृतप्रतीको घृत्यो निरेधि घृतं पीत्वा मर्चारुकव्यं पिदेव पुत्रमभिरक्षतादिमम् उपावरोह जातवेदः पुनश्चं देवेभ्यो हव्यं वहनः प्रजानन् आयुः प्रजागं वयमस्मासु देक्षजश्रोदीतिः नोतरोणे अग्नाय हिवेतये गृणानो हव्यदातये निहोदा सत्सुपरेषि अर्धेन मन्यस्व अनुमतेन मन्यस्व सरस्वतेन मन्यस्व देवसवितप्रसवा ओं तत्सवितर्वरेण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात् ब्रह्मज्ञानं प्रथमं पुरस्ताद्विसीमतस्सुरुचो वेन आवह सपुत्न्या उपमा सविष्टास्य तश्च योनिमसतश्च विवह ओं भूर्ब्रह्माणमावाहयामि प्रजापतिमावाहयामि पितामहमावाहयामि हिरण्यगर्भमावाहयामि ब्रह्मणे नमः इदमासनम् ओं सोमो धेनगुं सोमो अर्वन्तमाशकं सोमो वीरं कर्मण्यं दधातु साधन्यं विदज्जगुं सभेयं पितुश्रवणं यो ददाश तस्मै ओं भूस्सोमावाहयामि यज्ञाङ्गमावाहयामि इन्दुमावाहयामि चन्द्रमावाहयामि सोमस्य इदमासनम् ओं ब्रह्मन् प्रोक्षिष्यामि प्रोक्षयज्ञं देवतावर्धयत्वं नाकस्य पृष्ठे यजमानो अस्तु सप्तर्षीनागुं सुकृतामित्रलोकस्तत्रेमं यज्ञं यजमानं च देहि ओं प्रोक्ष सोमं प्रोक्षिष्यामि प्रोक्षयज्ञं देवतावर्धयत्वं नाकस्य पृष्ठे यजमानो अस्तु सप्तर्षीनागुं सुकृतामित्रलोकस्तत्रेमं यज्ञं यजमानं च देहि ओं प्रोक्ष कृष्णो स्याखरेष्टो अग्निये त्वा स्वाहा वेदिरसि परीशे त्वा स्वाहा बर्हिरसि स्तृभ्य स्वाहा स्वाहा दिवे त्वा अंतरिक्षाय त्वा पृथिव्यै त्वा स्पोषाय त्वा स्वाहा देवेभ्यः विष्णोस्तुपोऽसि दक्षिणतो विष्णोस्तुपोऽसि उत्तरदवदीच्यैर्युञ्जनमसि विष्णोस्तुपोऽसि पश्चिमतश्चोदत्तां देवेभ्यो विष्णोस्तुपोऽसि यजमानस्य परिधिरीडितः ओं ब्रह्मण्डपः प्रणयष्यामि यजमानवाचं यच्च प्रणययज्ञं देवतावर्धयत्वं नाकस्य पृष्ठे यजमानो अस्तु सप्तर्षीनागुं सुकृतामित्रलोकस्तत्रेमं यज्ञं यजमानं च देहि ओं प्रणय सोमापः प्रणयष्यामि यजमानवाचं यच्च प्रणययज्ञं देवतावर्धयत्वं नाकस्य पृष्ठे यजमानो अस्तु सप्तर्षीनागुं सुकृतामित्रलोकस्तत्रेमं यज्ञं यजमानं च देहि ओं प्रणय को वो युनक्ति सवो युनक्तो पात्राणि देवयज्ञायै ओं ब्रह्माणमा प्रजापतिमावाहयामि इन्द्रमावाहयामि अग्निमावाहयामि सोममावाहयामि अग्निमावाहयामि सोममावाहयामि अग्निसोममावाहयामि प्रजापतिमावाहयामि मित्रमावाहयामि वर्णमावाहयामि आर्जानावाहयामि अश्विनमावाहयामि पोषणमावाहयामि कक्षमावाहयामि कक्षदेवसोममावाहयामि औपासनयज्ञमावाहयामि यज्ञदेवविश्वान् देवानावाहयामि सर्वदेवानावाहयामि आद्यभागे प्रजापतियजुष्ट निरूपामि इंद्रायजुष्ट निरूपामि अग्नियजुष्ट निरूपामि सोमायजुष्ट निरूपामि अग्नियजुष्ट निरूपामि सोमायजुष्ट निरूपामि अग्निशोमाभ्यां जुष्ट निरूपामि प्रजापतियजुष्ट निरूपामि इंद्रायजुष्ट निरूपामि वसुभ्योजुष्ट निरूपामि मरुभ्योजुष्ट निरूपामि रुद्रेभ्योजुष्ट निरूपामि अपौपस्पृश्य श्री महाविष्णुवेजुष्ट निरूपामि बृहस्पतियजुष्ट निरूपामि मित्रायजुष्ट निरूपामि वरुणायजुष्ट निरूपामि आदित्येभ्योजुष्ट निरूपामि अश्विभ्यां जुष्ट निरूपामि पूष्णयजुष्ट निरूपामि कक्षायजुष्ट निरूपामि कक्षदेवत सोमायजुष्ट निरूपामि औपासनयज्ञायजुष्ट निरूपामि यज्ञदेवविश्वेभ्यो देवेभ्योजुष्ट निरूपामि सर्वदेवेभ्योजुष्ट निरूपामि आद्यं तृप्यजुष्टयामि चिरं तृप्यजुष्टयामि अग्ने ज्योतिरसि समितसि स्वाहा
अमृतवशिवारुणमसि अन्तरितगं रक्षो अन्तरित आरातयः प्रत्युष्टगं रक्षो प्रत्युष्ट आरातयः चित्पतिस्वापनात् त्वच्चिद्रेण पवित्रेण वसो सूर्यस्य रश्मिभिः वाक्पतिस्वापनात् त्वच्चिद्रेण पवित्रेण वसो सूर्यस्य रश्मिभिः देवस्त्वा सवितापनात् त्वच्चिद्रेण पवित्रेण वसो सूर्यस्य रश्मिभिः सर्वं मूलाग्राभ्यां कृतज्ञस्पर्शयित्वा अभ्यर्च अक्षता आद्याचरुभिः इंद्राय नमः अग्नेय नमः ओम इंद्राय नमः अग्नेय नमः यमाय नमः वरुणाय नमः वायुवे निर्निधये नमः वायुवे नमः कुबेराय नमः ईशानाय नमः ओम अग्नेय नमः जातवेदसे नमः हुतवहाय नमः सहोजसे नमः अजराप्रभवे नमः अग्निपुरुषाय नमः अर्धेन मन्यस्व अनुमदेन मन्यस्व सरस्वतेन मन्यस्व देवसवितप्रसवा ओम षष्टिशतसहस्रान्येतमक्षितमद्भुतमानयाम् अयन्त यद्मात्मा जातवेदस्तेनेध्यस्वर्धस्व चेद्धवर्धे चास्मान् प्रजया पशुभिर्ब्रह्मवर्चसेनान्नाध्येन ब्रह्मन् सोममिद्ममादात्से आदत्वा समेधय स्वाहा वायुव्यादाग्नयान्तं स्वाहा नैऋत्यादिशानान्तं स्वाहा अग्नेये स्वाहा सोमाय स्वाहा अग्निसोमाभ्याग स्वाहा प्रजापते स्वाहा इंद्राय स्वाहा वसुभ्य स्वाहा मरुभ्य स्वाहा रुद्रेभ्य स्वाहा अभवपुस्पृश्य श्री महाविष्णवे स्वाहा बृहस्पते स्वाहा मित्राय स्वाहा वरुणाय स्वाहा आदित्येभ्य स्वाहा अश्विभ्यां स्वाहा पूष्णे स्वाहा कक्षाय स्वाहा कक्षदेवत सोमाय स्वाहा औपासन यज्ञाय स्वाहा यज्ञदेवते विश्वेभ्यो देवेभ्य स्वाहा सर्वदेवेभ्य स्वाहा द्रव्याभिगार्याचरं सावित्र्या गृहीत्वा ओं भो स्वाहा ओं भुव स्वाहा ओं शिव स्वाहा ओं भोर्भुवस्व स्वाहा अर्धेन्वमग्रस्ताः अनुमतेन्वमग्रस्ताः सरस्वतेन्वमग्रस्ताः देवसवितप्रासाभिः ओं भोः श्री श्रीनिवासस्वामिनः वैवाहिकमहोत्सवकर्मणि आघारान्ते सर्वदोषप्रायश्चित्तार्थम् अतो देवादिवैष्णवहोमं करिष्ये अर्धेन मन्यस्व अनुमतेन मन्यस्व सरस्वतेन मन्यस्व देवसवितः प्रसवाम् ओम अतो देवा अवन्तनो यतो विष्णुर्वचक्रमे पृथिव्याः सप्तधामभिस्वाहा इदं विष्णुर्वचक्रमे त्रेधानतदेपदं समूढमस्य पागुंसरे स्वाहा त्रीणि पदाविचक्रमे विष्णुर्गोपा अधा आप्यः ततो धर्माणि धारयन् स्वाहा विष्णोः कर्माणि पश्यत यतो व्रतानि पश्पशे इन्द्रस्य युज्यशखा स्वाहा तद्विष्णोः परमं पदकं सदा पश्यन्ति सूरयः दिवि वचक्षुरार्धग् स्वाहा तद्विप्रासो विपन्यवो जाग्रवागं सस्यमिन्दते विष्णोर्यत्परमं पदग् स्वाहा ओं भो स्वाहा ओं भव स्वाहा ओं शिव स्वाहा ओं भोर्भुवस्व स्वाहा हरतेन्वमग्रस्ताः अनुमतेन्वमग्रस्ताः सरस्वतेन्वमग्रस्ताः देवसवितप्रासाभिः దేవుడు దేవియునదే తెరదీయరే పువ్వుల దండలు తీసి పువ్వులీయరే దేవుడు దేవియునదే తెరదీయరే పువ్వుల దండలు తీసి పువ్వులీయరే నిద్దురదేరా గక్కన మేలుకొని ఉన్నతి మొకాలు చూచేరొకరొకరు కన్నుల నిద్దురదేరా గక్కన మేలుకొని ఉన్నతి మొకాలు చూచేరొకరొకరు పన్నీరందియరే
దాటరే దేవుడు దేవియునదే తెరదీయరే పూల దండలు తీసి పువ్వులీయరే నగవులు నగుకొంటా నంటున లేచి కూచుండి ఒగి కురులు దిద్దేరు ఒకరొకరు నగవులు నగుకుంటా నంటున లేచి కూచుండి పోగి కురులు దిద్దేరు ఒకరొకరు గగనద్దాలు చూపరి తతితో బాగాలీయరే గగనద్దాలు చూపరి తతితో బాగాలీయరే మొగరు దేర కస్తూరి ఉండలీయరే దేవుడు దేవియునదే తెరదీయరే పూల దండలు తీసి పువ్వులీయరే చలాదీశం శ్రియాధ్యాసితవక్షసం శృతిచేతన మందారం శ్రీనివాసమహం భజే నమో గురుభ్య శ్రీమభ్య పరమేభ్యో నమో నమః నమో వికటసే తస్మై నారాయణతనో భవేత్ ఓం అథ భగవతో మహాపురుషస్య శ్రీమదాదినారాయణస్య అచింత్య పరిమితశక్త్యా భ్రియమాణస్య మహాజలోకస్య మధ్యే పరిభ్రమణమానానాం అనేకకోటి బ్రహ్మాండానామేకతమే పృథివ్యప్తేజో వాయువ్యాకాశాహంకార మహదవ్యక్తాఖ్య సప్తావరణేరావృతే अस्मिन् महति ब्रह्माण्डे आधारशक्ति श्री वराह कूर्मानन्ताष्टदिग्गजो परिप्रतिष्ठितानाम् अतल वितल सुतल तलातल रसातल महातल पातालाक्ष सप्तलोकानां ऊर्ध्वभागे भूलोके भुवर्लोक सुवर्लोक महर्लोक जनोलोक तपोलोक सत्यलोकाक्ष षण्लोकानामधो भागे महानालायमानस्य फणिराजशेषस्य सहस्रपणामणिमण्डलमण्डिते ऐरावत पुण्डरीकवामनकुमुदाञ्जन पुष्पदन्त सार्वभौम सुप्रतीकाख्य अष्टदिग्दण्ड शुण्डादण्डोदम्बिते अमरावती तेजोवती संयमनी रक्षोवती सिन्धुमती गन्धवत्यलकावती यशोवती च्यष्टदेवपुरी विराजते इंद्राग्नियम निर्ऋतिवर्णवायुकुबेर ईशानाख्य अष्टलोकपालक परिपालिते लोका लोकाचलवलीयते लवनेक्षुशिरा सर्पिदधिक्षीर शुद्धोदकाख्य सप्तार्णव प्रवृते जम्बूप्लक्षकुशक्रौञ्च शाकशाल्मलिपुष्कराख्य सप्तद्वीपदीपिते माहेन्द्रमलयमुद्रक्षवद्विन्द्य पारियात्राख्य सर्व सप्तकुलपर्वत विराजिते भारत किं पुरुषारीलावत्र भद्राश्वकेतुमाल हिरण्यकरमणककुर्वर्षाख्य नववर्षाणां मध्ये भरतवर्षे इंद्रकशेखरताम्रकपुन्नागगन्धर्व सौम्यवर्णभरताख्य नवखण्डानां मध्ये भरतखण्डे महासरोरुहाकार 50 कोटि योजन विस्तीर्ण भूमण्डले लक्षयोजन विस्तीर्ण जम्बूद्वीपे दण्डकारण्ये प्रजापति क्षेत्रे कर्म भूमौ अवंती कुरुक्षेत्रादि समभूमध्यरेखायाः पूर्वदिग्भागे मेरोर्दक्षिणभागे श्री आदिवराह क्षेत्रे वेंकटाचले मम अनेक जन्मसु इह जन्मनि च ये दक्षिणपर्यन्तं बाल्ययौवनकौमारवार्तकेषु रहसि प्रकाशे च आवृत्त अनावृत्त महापातकादि विविधेभ्यो महाघोरेभ्यो नरकेभ्यः उत्तीर्य तिले सूर्यमण्डलपर्यन्तं कृतराशे वर्षसहस्रावसाने एकैक तिलापकर्षणक्रमेण सर्वरास्योपसंहितकाले श्रीहरिलोके निवासित्यर्थं
त्रिगुणीकृत अग्निष्टोम अतिरात्राप्तोर्यामसान्तपन वाजपेय पौण्डरीकादि शतक्रतु पुण्यफलावाप्त्यर्थम् आमोद प्रमोद सम्मोद वैकुण्ठाक्षलोकेषु सालोक्य सामीप्य सारूप्य सायुज्यमिति चतुर्विध मोक्षफलसिद्ध्यर्थं श्री लक्ष्मीनारायण प्रीत्यर्थं कोटि चातुर्लक्ष प्रमाणेन वेदोक्त विधानेन नानाविध शास्त्र मार्गेण श्री वैकानस भगवत्शास्त्र प्रकारेण मरीच्युक्त प्रकारेण हेमाद्रि कन्यादान फलावाप्त्यर्थं कन्यादानं करिष्ये। अस्य श्रीमदादि नारायणस्य अनेक कोटि ब्रह्मांड नायकस्य अनंत कल्याण गुणगण गांभीर्यस्य दिव्य मंगल विग्रहस्य शंखचक्र गदा पद्मांकित कोटि सूर्य प्रकाशस्य श्रीमतो वैकुंठ नायकस्य श्रीमत् वैखानस भगवत शास्त्र मार्गेण आंगीरस बारहस्पत्य भारद्वाज त्रयारुषय प्रवरान्वित भारद्वाज गोत्रोद्भवस्य पंचविध व्यूह विभेदेन प्रवर्तमानस्य अर्चावतार प्रद्युम्नावतारस्य श्री महाविष्णोः परब्रह्मणो नप्त्रे आंगीरस बारहस्पत्य भारद्वाज त्रयारुषय प्रवरान्वित भारद्वाज गोत्रोद्भवस्य जगत्कारणभूतस्य त्रिगुणात्मकस्य मूल प्रकृति सुखीयमानस्य गुणत्रय कर्मणो विधिवशात् उत्पत्ति स्थिति लय कारणभूतस्य श्री महाविष्णोः आदिना परवासुदेव शर्मणः पौत्राय आंगीरस बारहस्पत्य भारद्वाज त्रयारुषय प्रवरान्वित भारद्वाज गोत्रोद्भवस्य समस्त देवता निकुट मकुट मणिगण विजृंभित पादारविंदस्य श्री अर्चावतार भगवत प्रद्युम्नावतारस्य श्री महाविष्णोः आदिरानन शर्मणः पुत्राय आंगीरस बारहस्पत्य भारद्वाज त्रयारुषय प्रवरान्वित भारद्वाज गोत्रोद्भवस्य भक्तलोक परिपालनाय किरीटहार केयूर दिव्याभरणभूषिताय दिव्यावताराय प्रपन्न पारिजाताय स्वर्णगरुड वाहनारूढ़ाय अचिंत्याद्भुत नित्य यौवन स्वभाव लावण्य तेजो रत्नाकराय अखिल शाखाच्छायिनौ अखिल लोक पवित्र गोत्राय श्रवण नक्षत्रे मकर रासो जाताय श्री श्रीनिवास स्वामी परब्रह्मणे वराय ऋग्यजुस्सामाथर्वण सकल वेदाध्यायिनी काश्यपावत्सार भार्गवच्यवनाप्नुवौरो वैदुल पंचारुषय प्रवरान्वित भार्गवस गोत्रोद्भवीं सर्वालंकारवतीं सम्मोहन संसेवित पादारविंदां श्री महाविष्णोः वक्षस्थल निवासिनीं आनंद गुणात्मिकां भृगोः संकल्पतनयां उत्तरा फल्गुनी नक्षत्रे कन्या रासो जातां श्रीदेवी नाम्नीं इमां कन्यां दास्यामि। ऋग्यजुस्सामाथर्वण सकल वेदाध्यायिनीं काश्यपावत्सारणैद्रवत्रयार्षय प्रवरान्वित काश्यपश गोत्रोद्भवीं सर्वालंकारवतीं सकल सुरांगन संसेवित पादारविंदां श्री महाविष्णोः अत्यंत मनोहरीं अत्यंत सौंदर्यवतीं बहुश्यामलांगीं रेवती नक्षत्रे कन्या रासो जातां श्री भूदेवी नाम्नी इमां कन्यां दास्यामि। कन्यां कनक संपन्नां कनकाभरणैर्युतां दास्यामि विष्णुवेद्यं ब्रह्मलोकजिगीषया कन्यां अलङ्कृतां साध्वीं सुशीलाय सुमेधसे प्रेतोऽहं प्रयस्यामि धर्मकामार्थसिद्धये।
सावित्रीं माङ्गल्यं तन्तनानेन लोकरक्षणहेतवे अन्ते बध्नामि सुभगे रक्षत्वं भवनत्रयम् श्रीदेव्यै नमः माङ्गल्यधारणं करोमि प्रजापति सोमगुं राजा नमस्सुतां तंत्रयो वेदान्वर्षिध्यन्तां तान् हस्ते कुरतान् अतः सीता सावित्रीं माङ्गल्यं तन्तनानेन लोकरक्षणहेतवे देवध्नामि शुभगे रक्षत्वं भवनत्रयम् भूदेव्यै नमः माङ्गल्यधारणं करोमि माङ्गल्यधारणं मुहूर्तस्य मुहूर्तो अस्तु చూడరే ఒకరికొకరి అన్యోన్యము చూడరే సకలము నెరిగిన సరసులే వీరు ఒకరికొకరి అన్యోన్యము చూడరే సకలము నెరిగిన సరసులే వీరు ఒకరికొకరి అన్యోన్యము చూడరే చలి చంద్రముఖము సిరుల నాయకుడు కలువల కన్నుల కడుజూచే చలి చంద్రముఖము సిరుల నాయకుడు కలువల కన్నుల కడుజూచే చెలువ సూర్య తేజపు పతిని మరలా చెలువ సూర్య తేజపు పతిని మరలా జలజాక్షంబుల సతియును జూచే జలజాక్షంబుల సతియును జూచే ఒకరికొకరి అన్యోన్యము చూడరే సకలము నెరిగిన సరసులే వీరు ఒకరికొకరి అన్యోన్యము చూడరే भोजर्षकं समान आयुः प्रमोषे स्वाहा न अग्नेव्रणस्य विद्वान् देवस्य हेडो वयशिष्टाः यजिष्ठो वह्नितमस्सोचशोनो विश्वान् द्वेषाकं सुप्रमुद्यस्मत् स्वाहा सत्तन्नो अग्नेवमो भवति नेजिष्ठो अस्यावशो व्युष्टौ अवयक्षणो वर्णगं ददानो व्रीहिमणिगं सुहवान येदित् स्वाहा त्वमग्ने अयास्य यासन् मनसाहितः अयासन् हव्यमो हि शेयानो देहि भेषजग् स्वाहा ओं भू स्वाहा ओं भव स्वाहा ओं शिव स्वाहा ओं भोर्भवस्व स्वाहा अर्धेन्वमग्रस्ताः अनुमतेन्वमग्रस्ताः सरस्वतेन्वमग्रस्ताः देवतवितप्रासावीः स्यां सुहृतो श्री श्रीनिवासस्वामिनः वैवाहिकमहोत्सवकर्मणि
लाजहं कृष्ये अर्धेन मन्यस्व अनुमतेन मन्यस्व सरस्वतेन मन्यस्व देवसवितप्रसवाम् ॐ ॐ इमान् लाजानावपामि समृद्धिकरणान् मम तुभ्यन्त संवदनान् तदग्निरनुमन्यताम् इयं नार्युपब्रूतेक्नो लाजानावपन्ति दीर्घायुरस्तु मे पदरेदन्तान् ज्ञातयो मम स्वाहा ॐ इमान् लाजानावपामि समृद्धिकरणान् मम तृप्यन्त संवदनान् तदग्निरनुमन्यताम् इयं नार्युपब्रूतेक्नो लाजानावपन्ति दीर्घायुरस्तु मे पदरेदन्तान् ज्ञातयो मम स्वाहा ॐ इमान् लाजानावपामि समृद्धिकरणान् मम तृभ्यन्त संवदनान् तदग्निरनुमन्यताम् इयं नार्युपब्रूतेक्नो लाजानावपन्ति दीर्घायुरस्तु मे पदरेदन्तान् ज्ञातयो मम स्वाहा ॐ भो स्वाहा ॐ भुव स्वाहा ॐ सुव स्वाहा ॐ भोर्भुवस्व स्वाहा अर्धेन्वमग्रस्ताः अनुमतेन्वमग्रस्ताः सरस्वतेन्वमग्रस्ताः देवसवितः प्रासावीः श्री श्रीनिवासस्वामिनः वैवाहिकमहोत्सवकर्मणि सर्वदोषप्रायश्चित्तार्थम् अतो देवादि वैष्णवहोमं करिष्ये अर्धेन मन्यस्व अनुमतेन मन्यस्व सरस्वतेन मन्यस्व देवसवितप्रसवाम् ॐ अतो देवा अवन्तनो यतो विष्णुर्वचक्रमे पृथिव्याः सप्तधाम विस्वाहा इदं विष्णुर्वचक्रमे त्रेधानतिदेपदं समूढमस्य पागुंसरे स्वाहा त्रीणि पदावचक्रमे विष्णुर्गोपाधाभ्यः ततो धर्माणि धारयन् स्वाहा विष्णोः कर्माणि पश्चातयतो व्रतानि पश्पशे इन्द्रस्य युज्यशिखा स्वाहा तद्विष्णोः परमं पदकं सदा पश्यन्ति शौर्यः दिवि वचक्षुरारतग् स्वाहा तद्विप्रासो विपन्यवो जाग्रवागं सस्यमिन्दते विष्णोर्यत्परं पदग् स्वाहा ॐ भो स्वाहा ॐ भव स्वाहा ॐ सुव स्वाहा ॐ भोर्भुवस्व स्वाहा अर्धेन्वमग्रस्ताः अनुमतेन्वमग्रस्ताः सरस्वतेन्वमग्रस्ताः देवसवितप्रासावीः श्री श्रीनिवासस्वामिनः वैवाहिकमहोत्सवकर्मणि उपरिष्टादन्तहोमं करिष्ये अर्धेन मन्यस्व अनुमतेन मन्यस्व सरस्वतेन मन्यस्व देवसवितप्रसवाम् ॐ यदस्य कर्मणोत्यरीरुचं यद्वान्योनमिहाकरम् अग्निष्टस्विष्टकृद्विद्वान् सर्वग्रस्विष्टकं सुहतं करोतु स्वाहा अग्नये स्विष्टकृते सुहताहुताहुतीनां कामानागं समर्दयित्रे स्वाहा अग्नये स्वाहा अग्नेयेन्नादाय स्वाहा अग्नेयेन्नपतये स्वाहा प्रजापतये स्वाहा इंद्राय स्वाहा विश्वेभ्यो देवेभ्यः स्वाहा सर्वाभ्यो देवताभ्यः स्वाहा सर्वत्रैवादिष्टकं सर्वत्रैवानादिष्टं देवतममुष्मै स्वाहा अग्नेये सृष्टकृते सुहताहुताहुतीनां कामानागं समर्दयित्रे स्वाहा वास्तुपदये नमो वास्तुपतये स्वाहा यन्म आत्मना मुन्दाभूतग्निस्तत्पुनराः जातवेदा विचर्षणि स्वाहा पुनरग्निश्चक्षुरदात् पुनरिन्द्रो बृहस्पतिः पुनर्मे अश्विना युवं चक्षुरादत्तमक्षो स्वाहा इष्टेभ्यः स्वाहा वषडनिष्टेभ्यः स्वाहा भेषजं जुरिष्ट्यै स्वाहा दौराद्यै स्वाहा देवीभ्यः स्वाहा तनुभ्यः स्वाहा हृद्यै स्वाहा समृद्ध्यै स्वाहा सर्वसमृद्ध्यै स्वाहा एतोऽस्य ऋष्यमहि स्वाहा समिदसि तेजोमयि देहि स्वाहा यमस्य धीमहि मृत्योर्मे पाहि स्वाहा सूर्यस्य चक्षुर्मे पाहि स्वाहा सोमस्य धीमहि चित्तं मे पाहि स्वाहा वायोर्धीमहि प्राणान् मे पाहि स्वाहा ब्रह्मणो धीमहि बुद्धिं मे पाहि स्वाहा सप्तते अग्ने समितः सप्तजिह्वा सप्तऋषयः सप्तधाम प्रियाणि सप्तहोत्रा सप्तधात्वा यजन्ति सप्तयो नेरापुरनिश्वा घृतेन स्वाहा अग्निभक्तग् स्वाहा वेदिर्भक्तग् स्वाहा द्योर्भक्तग् स्वाहा पृथ्वीभक्तग् स्वाहा वोषधि वनस्पति गन्धर्वाप्सरसश्चैव भक्तग् स्वाहा अग्निर्जीर्णग् स्वाहा वेदिर्जीर्णग् स्वाहा द्योर्जीर्णग् स्वाहा पृथ्वीजीर्णग् स्वाहा वोषधि वनस्पति गन्धर्वाप्सरसश्चैव जीर्णग् स्वाहा समिन्द्रेण देवेभिरङ्क्तां दिव्यं नभो गच्छति यत् स्वाहा पूर्णमाहुतिं जुहोमि मनसा प्रजापतये स्वाहा अग्निर्जीर्णं वेदिर्जीर्णं द्योर्जीर्णं पृथिवीजीर्णं वोषधि वनस्पति गन्धर्वाप्सरसश्चैव जीर्णम् अग्निस्तृप्यतो वेदिस्तृप्यतो द्योस्तृप्यतो पृथिवीस्तृप्यतो ब्रह्माद्यास्तृप्यन्ताम् अर्धेन्वमग्रस्ताः अनुमतेन्वमग्रस्ताः सरस्वतेन्वमग्रस्ताः देवसवितप्रासावीः
पवित्रमस् पवित्रं मे भूयात् स्वाहा भूयात् स्वाहा अक्षतमक्षज्येजोहोमि अक्षतमक्षेष्टाः प्राच्यां दिश देवा ऋत्वजो मार्जयन्तां दक्षिणायां दिशमाशा पितरो मार्जयन्तां प्रतीच्यां दिश्या पवोषधयो वनस्पतयो मार्जयन्ताम् ऊर्ध्वायां दिशि यज्ञः संवत्सरो यज्ञपतिर्मार्जयन्ताम् अथो धराधरे नागे एभ्यो मार्जयन्ताम् पश्चिमतः परिधिमपनयाम् उत्तरतः परिधिमपनया पश्चिमतो विष्णोः सदनमसि उत्तरतो विष्णोः सदनमसि दक्षिणतो विष्णोः सदनमसि उत्तरतो विष्णोः सदनमसि प्राच्यां विष्णोः सदनमसि आप्यायन्तामापवोषधयो मरतां पृषतेस्तदिवङ्गत ततो नो वृष्टिमेरय स्वाहा शुद्ध्यन्तां देवसदरगं शुद्ध्यन्तां देवसदनं भूतिस्माते लभते नित्यगं सर्वयज्ञकृतं भवेत् अग्निमारतयोद्भविः त्रयायुषं जमदग्ने कस्तपस्य त्रयायुषं देवानां त्रयायुषं तन्मे अस्तु त्रयायुषं दीर्घायुत्वाय बलाय शताय शतञ्च वर्चसे त्रयायुषं यद्देवानां त्रयायुषं तन्मे अस्तु त्रयायुषम् महिरणाय चक्षसे योवश्यवतमोरसस्य भाजे दयहनः सतीर्यो मातरः तस्मा अरङ्गमामवो यस्य क्षया जन्मथा आपो जनेथा जनः अहं परस्मै भूयासं मयि मेधां मयि प्रजां यज्ञस्तेजो ददातु मयि मेधां मयि प्रजां इन्द्रियं ददातु मयि मेधां मयि प्रजां मयि सूर्यो भ्राजो ददातु प्रायश्चित्तान् विशेषाणि होमकर्माण्यकार्ये कायेन वाचा मनसेन्द्रियैर्वा बुद्ध्यात्मना वा सुकृते स्वभावान् करोमि यद्यत् सकलं परस्मै श्रीमन्नारायणायेति समर्पयामि पुनः पाद्यार्घ्याचमनीयं समर्पयामि ब्रह्मणे नमः सोमाय नमः सर्वोपचारान् समर्पयामि यदा सुखं यथा स्थानं प्रतिष्ठापयामि क्षेमार्थं पुनरागमनाय च आद्योपहारं निवेदयामि तत्सद्ब्रह्मार्पणमस्तु सर्वं श्री भूनीलासमेत श्री श्रीनिवासार्पणमस्तु
పిడికిట తలంబ్రాల పెండ్లి కూతురు, పిడికిట తలంబ్రాల పెండ్లి కూతురు, కొంత పెడమరలి నవ్వీనే పెండ్లి కూతురు. పిడికిట తలంబ్రాల పెండ్లి కూతురు, కొంత పెడమరలి నవ్వీనే పెండ్లి కూతురు. సిగ్గుబడి పెండ్లి కూతురు, పేరంటాండ్ల నడిమి పెండ్లి కూతురు, విభు పేరు పుచ్చ సిగ్గుబడి పెండ్లి కూతురు. పిడికిట తలంబ్రాల పెండ్లి కూతురు, కొంత పెడమరలి నవ్వీనే పెండ్లి కూతురు. బిరుదు పెండెము పెట్టే పెండ్లి కూతురు, నెర బిరుదు మగని కంటే పెండ్లి కూతురు. బిరుదు పెండెము పెట్టే పెండ్లి కూతురు, నెర బిరుదు మగని కంటే పెండ్లి కూతురు. తిరిదూరినప్పుడే పెండ్లి కూతురు, పతి పెరరేచి నిదివో పెండ్లి కూతురు. తిరిదూరినప్పుడే పెండ్లి కూతురు, పతి పెరరేచి నిదివో పెండ్లి కూతురు. పిడికిట తలంబ్రాల పెండ్లి కూతురు, కొంత పెడమరలి నవ్వీనే పెండ్లి కూతురు. ఓ